जटाचूटसमायुक्ते लोलाजिह्वान्तकारिणि द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रुं ह्रुं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेद्देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्वन्वन्दिते